Hare Krishna. My name is Nandanandan and today I am going to recite the 73rd to 90th shlokas of the 114 important shlokas of Bhagavad Gita. So let's start. 9.27 Yad karoshi yadashnashi yad juhoshi dadasi yad tapasyasi kaunteya tad kurushva madarpanam. 9.29 समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियाः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् 9.30 अपि चेत् सुदुराचारो भजते मामनन्यभक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि साः 9.32 मां हि पार्थव्यपश्रित्य येऽपि स्युपापयोनयः श्रियो वैश्यस्तथा शूद्रस्तेऽपि यान्ति परां गतिम् 9.34 मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः 10.8 अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः 10.9 मच्चित्तावद्गतप्राणा बोधयन्ता परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च 10.10 तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते 10.11 तेषामेवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयाम्यात्मभावस्तो ज्ञानदीपेन भास्वत 10.12 and 13 अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् अहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तदा असितो देवलो व्यासः स्वयं चैवाब्रवीषि मे 10.14 यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छात्वं मम तेजोंशसम्भवम् 11.54 भक्त्या त्वनन्याय शाक्य अहमेवां विदुर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परान्तप 11.55 मत्कर्मकृन्मत्परमो मद्भक्ता सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव 12.5 क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते 12.8 मय्येवामनः धत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः 12.9 अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय 12.10 अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि हरे कृष्ण